कृष्णो रक्षतु मां चराचर गुरुः कृष्णं नमस्याम्यहम् कृष्णेनामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे भक्तिरजञ्जलास्तु भगवन् हे कृष्ण तुभ्यं नमः प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं सर्वेषां पुनः स्वागतम्। निर्मला बालसुब्रमण्यन भगिनी। तद्बुद्धयस्तदात्मानः। निर्मला बालसुब्रमण्यन भगिनी। निर्मला बालसुब्रमण्यन भगिनी। Yes, ma'am. तद्बुद्धयस्तदात्मानः। तद्बुद्धयस्तदात्मानः तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः। तन्निष्ठास्तत्परायणाः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिम्। गच्छन्त्य पुनरावृत्तिम् गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः। ज्ञाननिर्धूतकल्मषाः ज्ञाननिर्धूतकल्मषाः। उत्तमम् उत्तमं वेल् आंटी अनबरसु भगिनी। तद्बुद्धयस्तदात्मानः। तद्बुद्धयास्तदात्मानः तद्बुद्धयास्तदात्मानः तद्बुद्धयस्तदात्मानः। तद्बुद्धयस्तदात्मानः Once again. तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः। तन्निष्ठास्तत्परायणाः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिम्। गच्छन्त्य पुनरावृत्तिम् गच्छन्त्य पुनरावृत्तिम् Sorry, गच्छन्त्य गच्छन्त्य पुनरावृत्तिम्। गच्छन्त्य पुनरावृत्तिम् गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः। ज्ञाननिर्धूतकल्मषाः ज्ञाननिर्धूतकल्मषाः। धन्यवादः वेल् चेण्टेड् उत्तमम्। जयलक्ष्मी एस भगिनी। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः। गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः। उत्तमं वेल् चेण्टेड्। धन्यवादः महोदय। गीता एनएस भगिनी। तद्बुद्धयस्तदात्मानः
तन्निष्ठास्तत्परायणाः तद्बुद्धस्तदात्मानः तन्निष्ठास्तत्परायणाः तद्बुद्धस्मानः तन्निष्ठास्तत्परायणाः This tadbuddhaya. तद्बुद्धयस्तदात्मानः This is okay. This once again. First one. Yes. तद्बुद्धयस्तदात्मानः उत्तम. गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः उत्तम. सुमन भगिनी तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः धन्यवादः. वेल चैंटेड. उत्तमम्. शारदा प्रसाद भगिनी तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः. फर्स्ट पद तद्बुद्धयस्तदात्मानः तद्बुद्धयस्तदात्मानः बुद्धयस्तदात्मानः. उत्तमं. तद्बुद्धयस्तदात्मानः. धन्यवादः. पद्मासनी भगिनी तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्यपि पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्यः पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः. उत्तमं. वेल चैंटेड. एनएस उषा देवी भगिनी विद्या विनय संपन्ने विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः Here Pandita Samadarshinaha. One is also it's pronounced Pandita Samadarshinaha. You will listen as Issa, double sa you will listen when you chant it. Pandita Samadarshinaha. Dhanyavadaha.
अनघा अनिल टेकेले भगिनी विद्या विनय संपन्ने विद्या विनय संपन्ने विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि ब्राह्मणे गविहस्तिनि ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च शुनि चैव स्वपाके च शुनि चैव स्वपाके च पंडिताः समदर्शिनः पंडिताः समदर्शिनः पंडिताः समदर्शिनः Here is Dirka. पंडिताः समदर्शिनः पंडिताः समदर्शिनः। धन्यवादः उत्तमं वेल चांटेड धन्यवाद। कुशला यस भगिनी विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः शुनि चैव स्वापाके च पंडितः समदर्शिनः शुनि चैव स्वापाके च पंडितः समदर्शिनः। See, शुनि चैव स्वपाके च शुनि चैव स्वपाके च दित्वा शुनि चैव स्वपाके च शुनि चैव स्वपाके च yes पंडिताः समदर्शिनः दर्शिनः समदर्शिनः। once again this those two padas alone शुनि चैव स्वपाके च पंडिताः समदर्शिनः दर्शिनः दर्शिनः। yes धन्यवादः उत्तमं धन्यवादः। धन्यवादः। श्यामला बी भगिनी विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः शुनि चैव स्वपाके च पंडिताः समदर्शिनः शुनि चैव स्वपाके च पंडिताः समदर्शिनः। उत्तमम् उत्तमं धन्यवादः। राधा एस के भगिनी विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः। क्षम्यतां मधुसूदनराव महोदय विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः। उत्तमम् उत्तमं थैंक यू सर। जयलक्ष्मी बाबजी भगिनी विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः। विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः। धन्यवादः वेल चांटेड उत्तमं। एम अनुराधा भगिनी चांद फुट श्लोका विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः। उत्तमं वेल चांटेड वेल चांटेड।
वसंती भगिनी इहैव तैर्जितः सर्गः इहैव तैर्जन स्वर्गः इहैव तैर्जितः सर्गः one more time tell me sir इहैव तैर्जितः इहैव तैर्जितः सर्गः इहैव तैर्जितः स्वर्गः correct sir तैर्जितः सर्गः तैर्जितः स्वर्गः सर्गः okay sir इहैव तैर्जितः सर्गः इहैव तैर्जितः स्वर्ग sorry सर्गः सर्गः इहैव तैर्जितः सर्गः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः येषां साम्ये स्थितं मनः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म निर्दोषं हि समं ब्रह्म निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः तस्मात् ब्रह्मणि ते स्थिताः तस्मात् ब्रह्मणि ते स्थिताः उत्तमम् उत्तमम् only this pada you can practice okay sir otherwise fine धन्यवादः धन्यवादः शैलजा एन भगिनी इहैव तैर्जितः सर्गः इहैव तैर्जितः सर्गः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः येषां साम्ये स्थितं मनः येषां साम्ये स्थितं मनः स्थितं मनः स्थितं मनः don't stress this स्थितं मनः स्थितं मनः निर्दोषं हि समं ब्रह्म निर्दोषं हि समं ब्रह्म निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः तस्मात् ब्रह्मणि ते स्थिताः तस्मात् ब्रह्मणि ते स्थिताः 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 yes तस्मात् ब्रह्मणि ते स्थिताः तस्मात् ब्रह्मणि ते स्थिताः yes if you practice number of times it will come so Okay. this will come number of times in the slokas धन्यवादः well chanted और उषा भगिनी इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः इहैव तेर्जितः सर्गः येषां साम्ये स्थितं मनः इहैव तेर्जितः सर्गः येषां साम्ये स्थितं मनः इहैव तैर्जितः इहैव तैर्जितः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः उत्तम उत्तम नागपद्मजा भगिनी इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः इहैव तैर्जितः
सर्गः येषां साम्ये स्थितं मनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः स्थिताः no don't stress on this sthitaah yes just practice on this only Mahaprana dhanyavadah uttamam सुचिरा भगिनी ikaiva tairjita sargah yesham samye sthitam manah nirdosham hi samam brahma tasmat brahmani te sthitaah इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः उत्तम सूर्य कुमारी भगिनी इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः उत्तम रत्नमाला भगिनी chant full sloka इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः here निर्दोषम don't no निर्दोषम ir will be very short निर्दोषम ir will be very short निर्दोषम yes निर्दोष not don't elongate that निर्दोषम hi samam brahma निर्दोषं हि समं ब्रह्म धन्यवादः well chanted चंद्रिका वेंकटरामन भगिनी न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं नोद्विजेत् प्राप्य च प्रियं नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मविद् ब्रह्मणि स्थितः yes धन्यवादः विजय कुमारी भगिनी न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं नोद्विजेत् प्राप्य सा प्रियं नोद्विजेत् प्राप्य सा प्रियं same प्राप्य only प्राप्य प्राप्य नोद्विजेत् प्राप्य च प्रियं नोद्विजेत् प्राप्य सा प्रियं स्थिरबुद्धिरसम्मूढः
स्थिरसम्मूढग स्थिरबुद्धिरसम्मूढग ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मविद् ब्रह्मणि स्थिरः ब्रह्मविद् ब्रह्मणि स्थिरः स्थितः स्थितः ब्रह्मविद् ब्रह्मणि स्थितः। उत्तमं वेल् चाण्टेड् लक्ष्मी बालन भगिनी न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम् न प्रीहेत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम् न प्रहृष्येत् प्रियं न प्रहिष्येत् प्रहृष्येत् प्रहिष्येत् प्रकृत्येत् प्रियं प्राप्य नोद्विजेत् नोद्विजेत् प्राप्य च प्रियम् प्राप्य once again न प्रहृष्येत् न प्रहयेत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम्. This you can practice a little bit. स्थिरबुद्धिरसम्मूढः स्थिरबुद्धिर्सम्मूढः स्थिरबुद्धिर्सम्मूढः स्थिरबुद्धिरसम्मूढः स्थिरबुद्धिर्सम्मूढः no is it wrong? स्थिरबुद्धिरसम्मूढः स्थिरबुद्धिर्सम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मविद् ब्रह्मणि स्थितः ब्रह्मविद् ब्रह्मणि स्थितः. धन्यवादः धन्यवादः. शैला भगिनी न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम् न प्रहृत् न प्रहृष्येत् न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्रहृष्ये. अस्तु लक्ष्मी भगिनी न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम्. न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम्. स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. उत्तमं वेल् चाण्टेड्. सारंगी महोदय न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. Here this is a Mahaprana. स्थिरबुद्धिरसम्मूढः स्थिरबुद्धिरसम्मूढः. Yes. धन्यवादः. उत्तमम्. रविशंकर भगिनी न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः.
न प्रहृष्येत् प्रियं प्राप्य नोद्विज्येत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. उत्तम उत्तम, well chanted, well chanted. पंकजवल्ली भगिनी Full श्लोका. न प्रहृष्येत् प्रियं प्राप्यः नोद्विज्येत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. Here prapya. Oh. न प्रहृष्येत् प्रियं प्राप्य. न प्रहृष्येत् प्रियं प्राप्य नोद्विज्येत् प्राप्य च प्रियम्. उत्तम उत्तम, well chanted. And the four shlokas. तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः. न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः. समापयामः. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांतिः. धन्यवादः. पुनर्मिलामः. धन्यवादः மகோதயா. அது சாய் ஈ வரதுக்கு அந்த அனுஸ்வர ரூல் படி சாம்யே தான் சாயேன்னு சொல்லலாமா மகோதயா? கரெக்டா? அது ஏஷாம் சாம்யே ஸ்திதம் மனஹ. அதுக்கு ஈ வருமா மகோதயா? வராது. சாம்யே தானா? அது சாம்யே தான். சா வருது இல்ல? சாம்யே அனுஸ்வர ஈ ஏ வருது இல்ல மகோதயா? அதனால ஈ வரதுக்கு வாய்ப்பு. சாயேன்னு சொல்லலாமா? ஏஷாம் அனுஸ்வர வச்சு சாம் சா வருது இல்ல? அங்க கேக்கல மகோதயா. ஏஷாம் சாம்யேல இம் சொல்றோம்ல, அதுக்கு பதில் ஈ சொல்லலாமான்னு கேக்குறேன். இங்கயா? சாயே சாயே த்ரீல இருக்கு. இங்க இந்த த்ரீல இருக்கு. அதாவது ஈகைவ தைதித சர்கஹ ஏஷாம் சாம்யே சொல்றோம் இல்லையா? சாம்யே அதுல இம்முக்கு சாம்யேல இம் சென்டர்ல வரதுக்கு பதிலா ஈ சொல்லலாமா அனுஸ்வர ரூல்லன்னு கேக்குறேன். இல்ல, இது சாம்யே தான். சாம்யே தான். ஓகே. அத மாதிரி அந்த 20th ஸ்லோகால இப்பு வரும் இல்லையா மகதே? பிரக்கு முன்னாடி ந பிரகர்ஷ்யேத் பிரியம் பிராப்ய. எஸ் எஸ். ஓகே. இங்க இப்பு வரணும் because this is தித்தம். ந பிரஹ்ஷ்யேத் பிரியம் பிராப்ய. ஓகே ஓகே மகதே. தட்ஸ் இட். थैंक यू மகதே. धन्यवाद. धन्यवाद महोदय. धन्यवाद भगिनी. धन्यवाद धन्यवाद महोदय. which can I here? अस्तु. हरि ओम. धन्यवादः महोदय. धन्यवादः महोदय. समापयामः महोदय. समापयामः. धन्यवादः. धन्यवादः.